दुर्लभम निर्वनो वध्यते व्याघ्रो निर्व्याघ्रं छिद्यते वनं तस्माद् व्याघ्रो वनं रक्षेत् वनं व्याघ्रं च पालयेत् शनशः कनशश्चैव विद्यामर्थं च साधयेत् शने नष्टे कुतो विद्या वने नष्टे कुतो धनम् अमन्त्रमक्षरं नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः दशपुत्रसमा कन्या दशपुत्रान् प्रवर्धयन् यत्फलं लभते मर्त्यस्य तल्लभ्यं कन्ययैकया एकमप्यक्षरं यस्तु गुरुः शिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यत्तत् वासो नृणे भवेत् पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम् मूढे पाषाणखण्डेषु रत्नसंज्ञा विधीयते स्वभावं न जहातेव साधुरापद्गतोऽपि सन् कर्पूरः पावकस्पृष्टं सौरभं लभते तराम् आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः परं परोपकारार्थं यो जीवति स जीवति